अथ 63 सर्गः। एतैरन्यैश्च बहुभिर्वाक्यैर्वाक्यविशारदः माम् प्रशस्याभ्यनुज्ञाप्य प्रविष्टः स स्वमालयम्। कन्दरात्विसर्पित्वा पर्वतस्य शनैः शनैः अहम् विन्ध्यम् समारुह्य भवतः प्रतिपालये। अद्यत्वेतस्य कालस्य वर्षम् साग्रशतम् गतम्। देशकालप्रतीक्षोऽस्मि हृदि कृत्वा मुनेर्वचः। महाप्रस्थानमासाद्य स्वर्गते तु निशाकरे। माम् निर्दहति सम्पातो वितर्कैर्बहुभिर्वृतम्। उदिताम् मरणे बुद्धिम् मुनिवाक्यैर्निवर्तये। बुद्धिर्यातेन मे दत्ता प्राणानाम् रक्षणे मम। सा मे पनयते दुःखम् दीप्ते वाग्निशिखातमः। बुध्यता च मया वीर्यम् रावणस्य दुरात्मनः। पुत्रः सन्तर्जितो वाग्भिर्नत्राता मैथिली कथम्। तस्या विलपितम् श्रुत्वा तौ च सीता वियोजितौ। न मे दशरथः स्नेहात् पुत्रेणोत्पादितम् प्रियम्। तस्य त्वेवम् ब्रुवाणस्य संहतैर्वानरैः सह। उत्पेततस्तदा पक्षौ समक्षम् वनचारिणा। स दृष्ट्वा स्वाम् तनुम् पक्षैरुद्गतैररुणच्छदैः प्रहर्षमतुलम् लेभे वानरांश्चेदमब्रवीत्। निशाकरस्य राजर्षेः प्रसादादमितौजसः। आदित्यरश्मिभिर्दग्धौ पक्षौ पुनरुपस्थितौ। यौवने वर्तमानस्य ममासीद्यः पराक्रमः। तमेवाद्यावगच्छामि बलम् पौरुषमेव च। सर्वथा क्रियताम् यत्नः सीतामधिगमिष्यथ। पक्षलाभो ममायम् वः सिद्धिप्रत्ययकारकः। इत्युक्त्वा तान् हरीन् सर्वान् सम्पातिः पतकोत्तमः। उत्पपातगिरेः शृङ्गाज्जिज्ञासुः खगमो गतिम्। तस्य तद्वचनम् श्रुत्वा प्रतिसंहृष्टमानसाः बभूवुर्हर्षार्दूला विक्रमाभ्युदयोन्मुखाः। अथ पवनसमानविक्रमाः प्लवगवराः प्रतिलब्धपौरुषाः। अभिजिदभिमुखाम् दिशम् ययुर्जनकसुता परिमार्गणोन्मुखाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 63 सर्गः।